अनन्तविजयं राजा कुन्दीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुकोशमणिपुष्पः काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराडश्च सात्यकिच्चापराजितः त्रिपदो द्रौपदेयाश्च सर्वशस्त्रदिवीपते सौभद्रश्च महाबाहुः सङ्गान्तत्मु पृथक् पृथक् सकोशोदात्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अदविवस्थितान् दृष्ट्वा दात्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः हृषीकेशं तथा वाक्यम् इदम् आहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावतेदानिरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं यदेत्रे समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्बुद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो कुटाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वार्थोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैदान् समवेदान् गुरूनिति तत्र पश्यस्थितान् पार्थः पितॄनदपि पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसदे हस्तात् त्वक्चैव परिदह्यते न च शक्नोमवस्थातुं प्रमदीव च मे मनः निमिद्यानि च पश्यामि विपरीतानि केशव।